அனைவருக்கும் நமஸ்காரங்கள். பரளை ஸ்ரீகாந்த சர்மா. மகாபாரத சம்பந்தமான விஷயத்தை ஒரு 4-5 வீடியோக்களாக நாம் பார்த்துள்ளோம். அதில் 2 பர்வாக்கள் இங்கே ஏற்கனவே நாம் பாராயணம் பண்ணியிருக்கிறோம். முதல் 2 அத்தியாயமும் தனித்தனி பர்வாவாகவே அமைகின்றது. இப்போ 3வது அத்தியாயம் பௌஷ்ய பர்வம் அப்படின்னு இந்த பர்வாவுக்கு பேர். இதில் ஜனமேஜயனுக்கு சரமாமூலமான ஏற்பமான சாபம். சரமா அப்படிங்கிறவள் ஜனமேஜனை சபிக்கக்கூடியது. ஜனமேஜயன் பின்னால் சோமஸ்வரவா அப்படிங்கிறவரை புரோஹித பதத்தில் வர்ணம் பண்ணுறார். ஆருணி, உபமன்யு, வேதர், உத்துங்கன் அப்படின்னு பல பேர்களுடைய குருபக்தி சொல்லப்படுகின்றது. உத்தங்கன் மேலே ஜனமேஜயன சர்ப்பயத்னத்துக்காக புரோத்சாகனம் பண்ணக்கூடியது. இவைகளெல்லாம் இந்த 3வது அத்தியாயத்தில் சொல்லப்படுகின்றது. மேலே 3வது அத்தியாய பாராயணம். ஸ்ரீமத் மகாபாரதே ஆதிபர்வணி ததந்தர்கத பௌஷ்யபர்வே தृतीयोऽध्यायः. சௌதிருவாச்ச जनमेजयः पारीक्षितः सह भ्रातृभिः कुरुक्षेत्रे दीर्घसत्रमुपास्ते. सस्य भ्रातरत्रयः सुरसेन उग्रसेनो भीमसेन इति तेषु तत्सत्रमुपासीनेषु आगच्छत् सारमेयः. स जनमेजयस्य भ्रातृभिः अभिहतः रोरूयमानो मातुः समीपम् उपागच्छत्. तं माता रोरूयमानमुवाच, किं रोदिषि, केनास्यभिहत इति. स एव मुक्तो मातरं प्रत्युवाच, जनमेजयस्य भ्रातृभिः अभिहतोऽस्मीति. तं माता प्रत्युवाच, व्यक्तं त्वया तत्रापराद्धं येनास्यभिहत इति. सतां पुनरुवाच, नापराध्यामि किञ्चिन्नावेक्षे हवींषि नावलिह इति. तच्छ्रुत्वा तस्य माता सरमा पुत्रदुःखार्ता तत्सत्रमुपागच्छत्. यत्र स जनमेजयः सह भ्रातृभिः दीर्घसत्रमुपास्ते. स तया क्रुद्धया, तत्रोक्तोऽयं मे पुत्रः न किञ्चित् अपराध्यति. आवेक्षते हवींषि नावलेडी किमर्थम् अभिहत इति. न किञ्चित् उक्तवन्तः ते. सा सानुवाद, यस्माद् अयम् अभिहतो अनपकारी तस्माद् अदृष्टं त्वां भयमागमिष्यतीति. जनमेजय एव मुक्तः देवशून्या सरमया वृषं सम्भ्रान्तो विषण्णश्चासीत्. सरस्मिन् सत्रे समाप्ते हास्तिनपुरं प्रत्येत्ये पुरोहितम् अनुरूपम् अन्विच्छमानः. परं यत्नमकरोत् यो मे पापगत्यां शमयेद् इति. स कदाचित् मृगयां गतः पुरोहितो जनमेजयः कस्मिंश्चित् स्वविषय आश्रममपश्यत्. तत्र कश्चित् ऋषिरासां चक्रे सुरश्रवा नाम. तस्य तपस्यभिरतः पुत्र आस्ते रोमश्रवा नाम. तस्य तं पुत्रमभिगम्ये जनमेजयः परीक्षितः पौरोहित्याय वव्रे. स नमस्कृत्य तमऋषिम् उवाच, भगवन् अयं तव पुत्रः
मम पुरोहितोऽस्त्विति। स एव मुक्तः प्रत्युवाच जनमेजयं भो जनमेजया पुत्रोऽयं मम सर्प्यां जातो महातपस्वी स्वाध्यायसम्पन्नः मत्तपो वीर्यसम्भृतः मच्छुक्रं पीतवत्याः तस्याः कुक्षौ जातः। समत्तोऽयं भवतः सर्वाः पापकृत्याः शमयितुमन्तरेण महादेवकृत्याम्। अस्य त्वेकम् उपांशुप्रदं यदेनं कश्चिद् ब्राह्मणः कञ्चिद् अर्थमिति यादेत् तं तस्मै दद्याद् अयं यद्येतद् उत्सहसे ततो नयस्वैनमिति। तेनैव मुक्तः जनमेजयः तं प्रत्युवाच भगवन् तत् तथा भविष्यतीति। कथं पुरोहितम् उपादाय उपावर्तः भ्रातॄनुवाच मयायं वृत उपाध्यायो यदयं ब्रूयाद् तत्कार्यम् अपि विचारयद्भिः इति। तेनैव मुक्तः भ्रातरस्तस्य तथा चक्रुः। स तथा भ्रातॄन् सन्दिश्य तक्षशिलां प्रत्यभिप्रदस्ते तं च देशं वंशे स्थापयामास। एतस्मिन्नन्तरे कच्चिद् ऋषिर्धौम्यो नामायोरस्तस्य शिष्याः त्रयो बभूवुः उपमन्युरारुणिर्वेदश्चेति। स एकं शिष्यमारुणिं पाञ्चाल्यं प्रेषयामास गच्छ केदारखण्डम् अध्यानेति। स उपाध्यायेन सन्दिष्ट आरुणिः पाञ्चाल्यः तत्र गत्वा तत्केदारखण्डं बद्धुं नासकत्। स क्लिश्यमानो पश्यदुपायं भवत्वेवं करिष्यामि। स तत्र संविवेश केदारखण्डे शयाने च तथा तस्मिन् तदुदकं दस्तौ। ततः कदाचित् उपाध्याय आयोदो धौम्यः शिष्यान् अपृच्छत् क्व आरुणिः पाञ्चाल्यो गत इति। ते तं प्रत्यूजुः भगवन् त्वयैव प्रेषितो गच्छ केदारखण्डं वधानेति। स एव मुक्तः तान् शिष्यान् प्रत्युवाच तस्मात् तत्र सर्वे गच्छामो यत्र स गत इति। स तत्र गत्वा तस्याह्वानाय शब्दं चकार भो आरुणे पाञ्चाल्यक्वादिवत्सैहीति। स तच्छ्रुत्वा आरुणिर उपाध्यायवाक्यं तस्मात् केदारखण्डात् सकसोत्थाय तमुपाध्यायम् उपतस्थे। प्रोवाचदैनम् अयम् अस्म्यत्र केदारखण्डे निःसरमाणमुदकम् अवारणीयं संरोद्धुं संविष्टो भगवत्शब्दं श्रुत्वैव सहसा विदार्य केदारखण्डं भवन्तम् उपस्थितः। तदभिवादये भगवन्तमाज्ञापयतु भवान् कमर्थं करवाणीति। स एव मुक्त उपाध्यायः प्रत्युवाच यस्माद् भवान् केदारखण्डं विदार्योऽस्ति तस्माद् उद्दालक एव नाम्ना भवान् भविष्यतीति उपाध्यायेनानुगृहीतः। यस्माच्च त्वया मद्वचनमनुष्ठितं तस्माद् श्रेयो वाप्स्यसि। सर्वे च ते वेदाः प्रतिभास्यन्ति सर्वाणि च धर्मशास्त्राणीति। स एव मुक्त उपाध्यायेनेष्टं देशं जगाम। अथापरः शिष्यस्तस्यैवायोधस्य धौमस्योपमन्योर्नाम
तं सोपाध्यायः प्रेषयामास वत्सोपमन्यो गारक्षस्वेति स उपाध्यायवचनाद् अरक्षत् गाः स जाहनिगा रक्षित्वा विपसक्षये गुरुगृहमागम्योपाध्यायस्य अग्रतः स्थित्वा नमश्चक्रे तमुपाध्यायः पीवानमपश्यदुवाच चैनं वत्सोपमन्यो केन वृत्तिं कल्पयसि पीवानसि दृढमिति स उपाध्यायं प्रत्युवाच भो भैक्ष्येण वृत्तिं कल्पयामीति तमुपाध्यायः प्रत्युवाच मयि अनिवेद्य भैक्ष्यं नोपयोक्तव्यमिति स तदेत्युक्त्वा भैक्ष्यं चरित्वोपाध्याय निवेदयत् स तस्मादुपाध्यायः सर्वमेव भैक्ष्यम् अगृह्णात् स तदेत्युक्त्वा पुनररक्षत् गाः अहनिरक्षित्वा दिशामुखे गुरुकुलमागम्य गुरोरग्रतः स्थित्वा नमश्चक्रे तमुपाध्याय तथापि पीबानमेव दृष्ट्वा उवाच वत्सोपमन्यो सर्वमशेषतः ते भैक्ष्यं गृह्णामि केनेदानीं वृत्तिं कल्पयसीति स एवमुक्त उपाध्यायं प्रत्युवाच भगवते निवेद्य पूर्वमपरं चरामि येन वृत्तिं कल्पयामीति तमुपाध्यायः प्रत्युवाच नैषा न्याया गुरुवृत्तिरन्येषामपि भैक्ष्योपजीविनां मृत्युपरोधं करोषि इत्येवं वर्तमानो लुब्धोऽसीति स तथेत्युक्त्वा गा अरक्षत् रक्षित्वा च पुनरुपाध्यायगृहमागम्य उपाध्यायस्य अग्रतः स्थित्वा नमश्चक्रे तमुपाध्याय तथापि पीबानमेव दृष्ट्वा पुनरुवाच वत्सोपमन्यो अहं ते सर्वं भैक्ष्यं गृह्णामि न जान्यच्छरसि पीबानसि भृशं केन वृत्तिं कल्पयसीति स एवमुक्तत्वमुपाध्यायं प्रत्युवाच भो एतासां गवां पयसा वृत्तिं कल्पयामीति तमुवाच उपाध्यायः ऐतन्यायं पय उपयोक्तुं भवतः मया नाभ्यनुज्ञातमिति स तथेति प्रतिज्ञाय गारक्षित्वा पुनरुपाध्यायगृहमेत्य गुरोरग्रतः स्थित्वा नमश्चक्रे तमुपाध्यायः पीबानमेव दृष्ट्वा उवाच वत्सोपमन्यो भैक्ष्यं नाश्नासि न जान्यच्छरसि पयो न पिबसि पीबानसि भृशं केनेदानीं वृत्तिं कल्पयसीति स एवमुक्त उपाध्यायं प्रत्युवाच भो फेनं पिबामि यमिमे वत्सा मातॄणां तनाद् पिबन्द उद्गिरन्ति तमुपाध्यायः प्रत्युवाच एते त्वदनुकम्पया गुणबन्धो वत्साः प्रभूततरं फेनमुद्गिरन्ति तदेषामपि वत्सानां मृत्युपरोधं करोष्येत्येवं वर्तमानः फेनमपि भवान् न पातुमर्हतीति स तथेति प्रतिश्रुत्य पुनररक्षत् गाः तदा प्रतिषिद्धो भैक्ष्यं नाश्नादि न जान्यच्छरति पयो न पिबति फेनं नोपयुङ्क्ते स कदाचिदरण्ये क्षुधार्तो अर्कपत्राणि अभक्षयत् स तैः अर्कपत्रै भक्षितैः क्षारतिक्तकडुरूक्षैः तीक्ष्णविपाकैः चक्षुषी उपहतोऽन्धो बभूव ततः सोऽन्धोऽपि सङ्क्रम्यमाणः कूपे पपात अथ तस्मिन् अनागच्छति सूर्ये च आस्तादरावलम्बिनी उपाध्यायः शिष्यानबोधत्
नायाति उपमन्युस्त ऊजुर्वनं गतो रक्षितुमिति तानाह उपाध्यायो मयोपमन्युः सर्वतः परिसिद्धः स नियतं कुपितः ततो नागच्छति चिरं ततो अन्वेष्येत्येवमुक्त्वा शिष्यैः सार्धमरण्यं गत्वा तस्याह्वानाय शब्दं चकार भो उपमन्यो क्वासि वत्सैहयेति स उपाध्याय वचनं श्रुत्वा प्रत्युवाचोच्चैः अयमस्मिन् कूपे पतितोऽहमिति तमुपाध्यायः प्रत्युवाच कथं त्वमस्मिन् कूपे पतित इति स उपाध्यायं प्रत्युवाच अर्कपत्राणि भक्षयित्वा अन्धीभूतोऽस्मि अतः कूपे पतित इति तमुपाध्यायः प्रत्युवाच अश्विनौ स्तुहि तौ देवभिषजौ त्वां चक्षुष्मन्दं कर्ताराविधि स एव मुक्त उपाध्येयेन उपमन्युरश्विनौ स्तोतुम् उपचक्रमे देवौ अश्विनौ वाग्भिः ऋग्भिः प्रपूर्वगौ पूर्वजो चित्रभानु गिरा वाशंसामि तपसा ह्यनन्दौ दिव्यो सुवर्णो विरजो विमानौ अधिक्षिपन्तो भुवनानि विश्वां हिरण्मयो शकुनी साम्परायौ नासत्यरस्त्रौ सुनसौ वैजयन्तौ शुक्लं वयन्तौ तरसा सुवेमो अजिव्ययन्तावसितं विवस्वतः त्रस्तां सुपर्णस्य फलेन वर्तिकाम् अमुञ्चतामश्विनो सौभगाय तावत् सुवृत्तावनमन्तमायया वहत्तमागारुणा उदावहन् षष्टिश्च गावत् त्रिशताश्च धेनवः एकं वत्सं सुवते तं दुहन्ति नानागोष्ठा विहिता एकदोहनाः तावश्विनो दुहतो घर्ममुख्यम् एकां नाभिं सप्तशता अराश्रिताः पृथिष्वन्या विंशतिरर्पिता अराः अनेमिचक्रं परिवर्तते जलं मायाश्विनौ समनक्तिचर्षणी एकं चक्रं वर्तते द्वादशारं षण्णाभिमेकाक्षमृतस्य धारणं यस्मिन् देवा अधिविश्वे विषक्ताः तावश्विनो मुञ्चरं मा विहीरतम् अश्विना बिन्दुममृतं वृत्तभूयौ चिरोदत्तामश्विनो दासपत्नी कित्वा गिरिमश्विनो गामुदाचरन्तौ तद्वृष्टिमह्ना प्रस्थितो वरस्य युवां दिशो जनयतो रसाग्रे समानं मूर्ध्निरसयानं वियन्ति तासां यादमृषयोऽनुप्रयान्ति देवा मनुष्याः क्षितिमाचरन्ति युवां वर्णान् विकुरुतो विश्वरूपान् ते धिक्ष्यन्ते भुवनानि विश्वा ते भानवोऽप्यनुसुताः शरन्ति देवा मनुष्याः क्षितिमाचरन्ति तौ नास्त्यावश्विनो वां महेहं सृजं च यां बिभृतः पुष्करस्य तौ नासत्याममृता वृथा वृते देवाः तत्प्रपतेन सूते मुखेन गर्भं लभते तां युवानौ यदासुरे तत् प्रपतेन सूते सद्यो जातो मातरमत्थिगर्भः तौ अश्विनो मुञ्जतो जीवसे गाः तोतुं न शक्नोमि गुणे भवन्तौ चक्षुर्विहीनः पतिसम्प्रमोहः दुर्गेऽहमस्मिन् पतितोऽस्मि कूपे युवां शरण्यौ शरणं प्रपद्ये इत्येवं तेनाभिष्टुतावश्विनौ
आजग्मतुराहुरश्चैनं प्रीतौ स्वयेषते अभूपोऽशानेनमिति स एव मुक्तः प्रत्युवाच नानुदमूचतुर्भगवन्तौ न त्वहम् एतम् अपूपमुपयुक्तो उपयोक्तुमुत्सहे गुरवे अनिवेद्येति ततस्तम् अश्विनावूचतुः आवाभ्यां पुरस्ताद् भवत उपाध्यायेनैवमेवाभिष्टुताभ्याम् अपूपौ दत्त उपयुक्तः स तेनानिवेद्य गुरवे त्वमपि तथैव कुरुष्व यथा कृतम् उपाध्यायेनेति स एव मुक्तः प्रत्युवाच एतत् प्रत्यनुनये भवन्तौ अश्विनो नोत्सहेऽहम् अनिवेद्य गुरवे अपूपम् उपयोक्तुमिति तम् अश्विनौ वाहतुः प्रीतौ स्वस्तवानया गुरुभक्त्या उपाध्यायस्य ते कार्ष्णाय सादन्ता भवतोऽपि किरण्मया भविष्यन्ति चक्षुष्मांश्च भविष्यसीति श्रेयश्चावाप्स्यतीति स एव मुक्तोऽश्विभ्यां लब्धचक्षुरुपाध्याये सकाशमागम्याभ्यवादयत् आदचक्षे च सजास्य प्रीतिमान् बभूव अहं चैनं यथाश्विनौ वाहतुस्तदा त्वं श्रेयोवाप्स्यसि सर्वे च ते वेदाः प्रतिभास्यन्ति सर्वाणि च धर्मशास्त्राणीति एषा तस्यापि परीक्षोपमन्योः अतापरः शिष्यस्तस्यैवायोधस्य धौम्यस्य वेदो नाम तमुपाध्यायः समाधिदेशवत्स वेद इहास्यतां तावत् मम गृहे कञ्चित् कालं शुश्रूषुणा च भवितव्यं श्रेयस्ते भविष्यतीति स तदेत्युक्त्वा गुरुकुले दीर्घकालं गुरुशुश्रूषणपरो अवसत् गौरिव नित्यं गुरुणा धूर्षु नियोज्यमानः शीतोष्ण क्षुतृष्णा दुःखसः सर्वत्र प्रतिकूलस्तस्य महता कालेन गुरुः परितोषं जगाम तत्परितोषाच्च श्रेयः सर्वज्ञतां चावाप एषा तस्यापि परीक्षा वेदस्य स उपाध्यायेन अनुज्ञातः समावृतस्तस्मात् गुरुकुलावासात् गृहाश्रमं प्रत्यपद्यत तस्यापि स्वगृहे वसतत्रयः शिष्या बभूवुः स शिष्यान् किञ्चिदुवाच कर्म वा क्रियतां गुरुशुश्रूषा चेति दुःखाभिज्ञो हि गुरुकुलवासस्य शिष्यान् परिक्लेशेन योजयितुं नेयेष अत कस्मिंश्चित् काले वेदं ब्राह्मणं जनमेजयः पौष्यश्च क्षत्रिया उपेत्य परयित्वोपाध्यायं चक्रतुः स कदाचित् याज्यकार्येण अभिप्रस्थित उत्तङ्गनामानं शिष्यं नियोजयामास भो यद् किञ्चित् अस्मद्गृहे परिहीयते तदिच्छाम्यहम् अपरिहीयमानं भवता क्रियमाणमिति स एवं प्रतिसन्दिश्योत्तङ्गं वेद प्रवासं जगाम हतोत्तङ्गः शुश्रूषुः गुरुनियोगमनुतिष्ठामानः गुरुकुले वसति स्म स तत्र वसमान उपाध्यायस्त्रीभिः सहिताभिः आहूयोक्ताम् उपाध्यायानीते ऋतुमती उपाध्यायस्य प्रोषितोऽस्यायतायं ऋतुबन्ध्यो न भवति तथा क्रियतामेषा विसीदतीति एवमुक्तः ता स्त्रियः प्रत्युवाच न मया स्त्रीणां वदनादितम् कार्यं करणीयं यह्यहम् उपाध्यायेन
सन्दिष्टो अकार्यमपि त्वया कार्यमिति तस्य पुनरुपाध्यायः कालान्तरेण गृहमाजगाम तस्मात् प्रवासात् स तु तद्वृत्तं तस्याशेषमुपलभ्य प्रीतिमानभूत् उवाच जैनं वत्सोत्तङ्गा किं ते प्रियं करवाणीति धर्मदो हि शुश्रूषितोऽस्मि भवता तेन प्रीतिः परस्परेण नौ समृद्धा तदनुजाने भवन्तं सर्वानेव कामानवाप्स्यसि गम्यतामिति स एव मुक्तः प्रत्युवाचे किं ते प्रियं करवाणीति एवमाहुः यश्चाधर्मेण वै ब्रूयात् यश्चाधर्मेण पृच्छति तयोरन्यतरप्रैति विद्वेषं चाधिगच्छति सोऽहम् अनुज्ञातो भवतेच्छामीष्टं कुर्वत्तम् उपहर्तुमिति तेनैव मुक्त उपाध्यायः प्रत्युवाच वत्सोत्तङ्गाउष्यतां तावदिनि स कदाचित् उपाध्यायम् आह उत्तङ्गा आज्ञापयतु भवान् किं ते प्रियमुपाहरामि कुर्वत्तमिति तमुपाध्यायः प्रत्युवाच वत्सोत्तङ्गा बहुशो मां योजयसि कुर्वत्तम् उपहरामीति तद्गच्छैनां प्रविश्योपाध्यायानीं पृच्छ किमुपाहरामीति एषा यद्ब्रवीति तदुपाहरस्वेति स एव मुक्त उपाध्यायेन उपाध्यायानीम् अपृच्छत् भगवती उपाध्यायेन अस्मि अनुज्ञातः गृहं गन्तुमिच्छामीष्टं ते गुर्वत्तम् उपहृत्या नृणो गन्तुमिति तदा ज्ञापयतु भवती किमुपाहरामि कुर्वत्तमिति तैव मुक्तोपाध्यायनि तमुत्तङ्गं प्रत्युवाच यच्च पौष्यं प्रति राजानं कुण्डले वीक्षितुं तस्य क्षत्रिययापि नद्धे ते आनयस्व तदुत्तेहनि पुण्यकं भवितादाभ्याम् आवद्दाभ्यां शोभमाना ब्रह्मणानि परिवेष्टुमिच्छामि तत्सम्पादयस्व एवं हि कुर्वतः श्रेयो भवितान्यथा कुतः श्रेय इति सेवमुक्तस्तया प्रातिष्ठोत्तङ्ग सपथि यत्सन् अपश्यत् ऋषभमतिप्रमाणं तमधिरूढं च पुरुषमतिप्रमाणमेव स पुरुष उत्तङ्गम् अभ्यभाषत भो उत्तङ्गैतत् पुरीशवस्य ऋषभस्य भक्षयस्वेदि स एव मुक्तो नैच्छत् समाह पुरुषो भूयो भक्षयस्वोत्तङ्गमा विचारयोपाध्यायेनापि ते भक्षितं पूर्वमिति स एव मुक्तो बाणमित्युक्त्वा तदा तद् वृषभस्य मूत्रं पुरीशं च भक्षयित्वोत्तङ्गः सम्भ्रमात् उत्थित एवाप उपस्पृश्य प्रतस्ते यत्र स क्षत्रियः पौष्यस्तमुपेत्यासीनम् अपश्यत् उत्तङ्गः स उत्तङ्गत्तमुपेत्यासीभिः अभिनन्द्य उवाच अर्ती भवन्तमुपागतोऽस्मीति स एनम् अभिवाद्योवाच भगवन् पौष्यः खल्वहं किं करवाणीति तमुवाच गुर्वर्तं कुण्डलयोः अर्थेन अभ्यागतोऽस्मीति ये वै ते क्षत्रिययापि नद्धे कुण्डले ते भवान् दातुम् अर्हतीति तं प्रत्युवाच पौष्यः प्रविश्यान्तःपुरं क्षत्रिया याच्यतामिति स तेनैव मुक्तः प्रविश्यान्तःपुरं क्षत्रियां नापश्यत् स पौष्यं पुनरुवाचेन युक्तं भवदाहम् अनुतेनोपचरितुं निहिते अन्तःपुरे क्षत्रिया सन्निहिता नैनां पश्यामि सेवमुक्तः पौष्यः क्षणमात्रं
विमर्श्योत्तङ्गं प्रत्युवाचनियतं भवानुच्छिष्टः स्मरदावन्नहिता क्षत्रिया उच्छिष्टेन शुचिना शक्तिया द्रष्टुं पतिव्रतात्वात् सैषा नाशुचे दर्शनम् उपैतीति अतैव मुक्त उत्तङ्गः स्मृत्वा उवाचास्ति खलु मयोच्चितेन उपस्पृष्टं गच्छतां चेदितं पौष्यः प्रत्युवाचेशते व्यतिक्रमो नोच्चितेन उपस्पृष्टं भवतीति शीघ्रं गच्छता चेति अतोत्तङ्गस्तं तदेक्त्वा प्लाङ्मुख उपविश्य सुप्रक्षालितपाणिपादवदनः निःशब्दाभिः अफेनाभिः अनुष्णाभिर्हृद्गदाभिः अद्भिस्त्रिपीत्वा द्विपरिभृज्य खान्यद्भिः उपस्पृश्य यान्लप्रं प्रविवेश ततस्तां क्षत्रियामपश्यत् सा च दृष्ट्वैव उत्तङ्गं प्रत्युत्थायाभिवाद्यो वाचस्वागतं दे भगवन् आज्ञापय किं करवाणीति स तामुवाचैते कुण्डले गुरुवर्तं मे भिक्षिते दातुमर्हसीति सा प्रीता तेन तस्य सद्भावेन पात्रमयमनतिक्रमणीयश्चेदि मत्वा ते कुण्डले अवमुच्यास्मै प्रायच्छद् आह तक्षको नागराजः सुभृशं प्रार्थयति अप्रमत्तः नेतुमर्हसीति स एव मुक्तस्तां क्षत्रियां प्रत्युवाच भगवती सुनिर्वृता भव न मां शक्ततक्षको नागराजो दर्शयितुमिति स एव मुक्त्वा तां क्षत्रियामामन्त्र्य पौष्य सकाशमागच्छत् आहतेनं भोः पौष्यप्रीतोऽस्मीति तमुत्तङ्गं पौष्यः प्रत्युवाच भगवन् शिरेण पात्रमासाद्यते भवान् च गुणवान् तदिच्छें श्राद्धं कर्तुं क्रियतां क्षण इति तमुत्तङ्गः प्रत्युवाच गतक्षण एवास्मि शीघ्रमिच्छामि यतोपमन्नम् अन्नमुपस्कृतं भवतेति सततेत्युक्त्वा यतोपमन्नेन अन्नेनैनं भोजयामास अतोत्तङ्गः सकेशं शीतमन्नं दृष्ट्वा अशुच्येद् इति मत्वा तं पौष्यमुवाच यस्मान्मे अशुच्यन्नं ददाति तस्माद् अन्धो भविष्यसीति तं पौष्यः प्रत्युवाच यस्माद् त्वमपि अदुष्टमन्नं दूषयसि तस्मात् त्वम् अनवत्यो भविष्यसीति तमुत्तङ्गः प्रत्युवाच न युक्तं भवता अन्नमशुचि दत्त्वा प्रतिशापं दातुं तस्माद् अन्नमेव प्रत्यक्षीकुरु ततः पौष्यः तदन्नम् अशुचि दृष्ट्वा तस्याशुचिभावम् अपरोक्षयामास अत तदन्नं मुक्तकेश्यात्र्या यत् कृतमनुष्णं सकेशं चाशुच्येदिति मत्वा तमसिमुत्तङ्गं प्रसादयामास भगवन्नेतद् अज्ञानाद् अन्नं सकेशम् उपाहृतं शीतं तत्क्षामये भवन्तं न भवेयम् अन्ध इति तमुत्तङ्गः प्रत्युवाच न मृषा ब्रवीमि भूत्वा त्वम् अन्धौ न चिरात् अनन्दो भविष्यसीति ममापि शापो भवता दत्तो न भवेदिति तं पौष्यः प्रत्युवाच न चाहं शक्तः शापं प्रत्यादातुम् अहि मे मन्युरद्याप्युपशमं
गच्छति किं चैतद् भवदा न ज्ञायते यथा नवनीतं हृदयं ब्राह्मणस्य आदिक्षुरो विहिततीक्ष्णधारः तदुभयमेतद् विपरीतं क्षत्रियस्य वाङ्नवनीतं हृदयं तीक्ष्णधारम् इति तदेवं गतेन शक्तोऽहं तीक्ष्णहृदयत्वादितं शापम् अन्यथा कर्तुं गम्यतामिति तमुत्तङ्गः प्रत्युवाच भवताहम् अन्यस्य अशुचिभावमारक्ष्य प्रत्यनुनीतः प्लाक्षते भीतं यस्माद् अदुष्टमन्नं दूषयसि तस्माद् अनपत्यो भविष्यसीति दुष्टे जान्ये नैष मम शापो भविष्यतीति साधयामः तावदित्युक्त्वा पुरादिष्टतोत्तङ्गस्ते कुण्डले गृहीत्वा सोपश्यत् अथ पथि नग्नं शबनकमागच्छन्दं मुहुर्मुहो दृश्यमानम् अदृश्यमानं च अतोत्तङ्गस्ते कुण्डले संन्यस्य भूमौ उदगार्तं प्रचक्रमे तस्मिन् अन्तरे क्षपणकत्वरमानमुपसृत्य ते कुण्डले गृहीत्वा प्राद्रवत् तमुत्तङ्गो विहृत्य कृतोदककार्यः शुचिः प्रयतो नमो देवेभ्यो गुरुभ्यश्च कृत्वा महता जवेन तमन्वयात् तस्य रक्षको दृढमासन्नः सतं जग्राह गृहीतमात्रः स तद्रूपं विहाय तक्षकस्वरूपं कृत्वा सहसा धरण्यां विवृतं महावीरं प्रविवेशां प्रविश्य च नागलोकं स्वभवनमा अगच्छत् अतोत्तङ्गस्तस्याः क्षत्रियाया वचः स्मृत्वा तं तक्षकम् अन्वगच्छत् स तद्बिलं दण्डकाष्ठेन सखान न जासकत् तं पश्यमानम् इन्द्रो पश्यत् स वज्रं प्रेषयामास गच्छास्य ब्राह्मणस्य साहाय्यं कुरुष्वेति अथ वज्रं दण्डकाष्ठम् अनुप्रविश्य तत् बिलमदारयत् तमुत्तङ्गोऽनुविवेश तेनैव बिलेन प्रविश्य च तं नागलोकपर्यन्तम् अनेकविध प्रासादहर्म्यबलभिः निर्यूह सरसङ्कुलमुच्चावज क्रीडाश्चर्यस्थानावकीर्णमपश्यत् स तत्र नागांस्तान् अस्तुवदेभिः श्लोकैः य ऐरावतराजानः दत्पाः समिति शोभनाः क्षरन्त इव धीमूताः स विद्योत्पवनेरिताः सुरूपा बहुरूपाश्च तथा कल्माषकुण्डलाः आदित्यवन्नाकपृष्ठे रेजुरैरावतोद्भवाः बहूनि नागवेश्मानि गङ्गायातीर उत्तरे तत्रस्थानपि संस्तौमि महतः पन्नगानहम् इत्येद् कोर्कांशुसेनायां चर्तुमैरावतं विना अदान्यशीतिरष्टौ च सहस्राणि च विंशतिः सर्पाणां प्रग्रहायान्ति धृतराष्ट्रो यदैजति ये जैनम् उपसर्पन्ति एतदूरपथं गताः अहम् ऐरावतज्येष्ठभ्रातृभ्यो करवं नमः यस्य वादः कुरुक्षेत्रे खाण्डवेजाभवत् पुरा तं नागराजमस्तौषं कुण्डलात्थाय तक्षकं तक्षकस्याश्वसेनस्य नित्यं सहचराबुभौ कुरुक्षेत्रं च वसतां नदीमिक्षुमती भनु जगन्यजस्तक्षकस्य सुदसेनेति यः सुतः अवसत् यो महद्युम्नि प्रार्थयन् नागमुख्यतां करवाणी सदाजाहं नमस्तस्मै महात्मने एवं तुत्वा स विप्रऋषि उत्तङ्गो जगोत्तमान् हैवते कुण्डले लेभे तदच्चिन्तामुपागमत् एवं तुमन्नपि नागान्
यदा ते कुण्डलेनालभत तदा पश्यत् त्रियौ तन्त्रे अधिरोप्य सुवे मे पटं वयन्त्यौ तस्मिन् तन्त्रे कृष्णाः सिताश्च तन्तवश्चक्रं चापश्यत् द्वादशारं षड्भिः कुमारैः परिवर्त्यमानं पुरुषं चापश्यत् अश्वं च दर्शनीयं सतान् सर्वान् तुष्टाव एभिर्मन्त्रपदेव श्लोकैः त्रीण्यर्पितान्यत्र शतानि मध्ये षष्टिश्च नित्यं चरति ध्रुवेऽस्मिन् चक्रे चतुर्विंशतिपर्वयोगे षड्वै कुमाराः परिवर्तयन्ति तन्त्रं चेदं विश्वरूपे युवत्यौ वयतस्तन्तून् सततं वर्तयन्त्यौ कृष्णान् सितांश्चैव विवर्तयन्त्यौ भूतान्यतस्रं भुवनानि चैव वज्रस्य भर्ता भुवनस्य गोप्ता वृत्रस्य हन्ता नमुजे निहन्ता कृष्णे वसानो वसने महात्मा सत्यानुतेयो विविनक्ति लोके यो वाजिनं गर्भमपां पुराणं वैश्वानरं वाहनमभ्युपैति नमोऽस्तु तस्मै जगदीश्वराय लोकत्रयेशाय पुरन्दराय ततः एनं पुरुषः प्राह प्रीतोऽस्मि तेऽहमनेन स्तोत्रेण किं ते प्रियं करवाणीति स त्वमुवाच नागामे वशमीयुरिति सदैनं पुरुषः पुनरुवाच एवम् अश्वमपमाने धमस्वेति यतो अश्वस्यापानमधमत् ततो अश्वाद्धम्यम् अमानात् सर्वस्रोतोभ्यः पावकार्चितः स धूमा निष्पेतुः ताभिर्नागलोक उपधूपितेऽथ सम्भ्रान्त तक्षकोऽग्ने तेजोभयाद् विषण्णः कुण्डले गृहीत्वा दहता भवना निष्क्रम्योत्तङ्गमुवाच इमे कुण्डले गृह्णातु भवानिति सते परिजग्राहोत्तङ्गः प्रदृह्येत कुण्डले चिन्तयत् अद्य तत् पुण्यकम् उपाध्यायान्यादूरं जाहम् अभ्यागतः सकतं सम्भावयेयमिति तत एनं चिन्तयानमेव स पुरुष उवाच उत्तङ्गा येनमेवाश्वमधिरोहत्वा क्षणेनैव उपाध्यायकुलं प्रापयिष्यतीति स तथेत्युक्त्वा तमश्वम् अतिरुह्य प्रत्याजगाम उपाध्यायकुलमुपाध्यायानि च स्नाता केशानावापयन्ति उपविष्टोत्तङ्गः नागच्छतीति चापायास्य मनोदधे अत तस्मिन्नन्तरे स उत्तङ्गः प्रविश्य उपाध्यायकुलम् उपाध्यायानीम् अभ्यवादयत् तेजास्यै कुण्डले प्रायच्छत् सा चैनं प्रत्युवाच उत्तङ्गादेशे कालोऽभ्यागतः स्वागतं देवस्सा त्वमनागसि मया न शप्तः तयत्तपोपस्थितं सिद्धिमाप्नुहीति अतोत्तङ्ग उपाध्यायम् अभ्यवादयत् तमुपाध्यायः प्रत्युवाच वत्सोत्तङ्गा स्वागतं ते किं चिरं कृतमिति तमुत्तङ्ग उपाध्यायं प्रत्युवाच भो तक्षकेन मे नागराजेन विग्रहः कृतोऽस्मिन् कर्मणि तेनास्मि नागलोकं तत्र च मया दृष्टे त्रियौ तन्त्रेऽधिरोप्ये पटं अयन्त्यौ तस्मिंश्च कृष्णाः सिताश्च तन्तवः किं तत् तत्र च मया चक्रं दृष्टं द्वादशारं षट्चैनं कुमाराः परिवर्तयन्ति तदपि किं पुरुषस्यापि मया दृष्टः स चापि कः अश्वश्चादिप्रमाणो दृष्टः स चापि कः पथि यच्छता च मया ऋषभो दुष्टत्तं च पुरुषोऽधिरूढत्तेनास्मि सोपचारमुक्त उत्तङ्गास्य ऋषभस्य पुरीशं भक्षय उपाध्यायेनापीते भक्षितमिति ततस्तस्य वचनात् मया
तदृषभस्य पुरीशमुपयुक्तं स चाभिगः तदेतद् भवतोपदिष्टमिच्छेयं श्रोतुं किं तदिति स तेनैव मुक्त उपाध्याय प्रत्युवाच एते त्रियो धाता विधाता च ये च ते कृष्णाः सिताः तन्तपस्ते रात्र्यहनि यदपि तच्चक्रं द्वादशारं षड्वै कुमाराः परिवर्तयन्ति तेऽपि षड्ऋतवः द्वादशारा द्वादशमासाः संवत्सरचक्रं यः पुरुषः सपर्जन्यो योऽश्वः स्वोऽग्निर्ये ऋषभस्त्वया प्रतिगच्छदादिष्टः स ऐरावतो नागराट् यच्चैनम् अधिरूढः पुरुषः सजेन्द्रो यदपि ते भक्षितं तस्य ऋषभस्य पुरीशं तदमृतं येन खल्वसि तस्मिन् नागभवने न व्यापन्नस्त्वं स हि भगवानिन्द्रो मम सखा त्वदनुक्रोशादिमम् अनुग्रहं कृतवान् तस्मात् कुण्डले गृहीत्वा पुनरागतोऽसि तत्सौम्ये गम्यतामनुजाने भवन्तं श्रेयो वाप्स्यतीति सोपाध्येयायेन अनुज्ञातः भगवानुत्तङ्गः क्रुद्धस्तक्षकं प्रदिचिकीर्षमाणो हस्तिनपुरं प्रतस्ते स हस्तिनपुरं प्राप्य न चिरादि विप्रसत्तमः समागच्छत राजानमुत्तङ्गो जनमेजयं पुरा तक्षशिलासंस्थं निवृत्तमपराजितं सम्यक् विजयिनं दृष्ट्वा समन्तात् मन्त्रिभिर्वृतं तस्मै जयाचितः पूर्वं यथा न्यायं प्रयुज्यतः उवाचैनं वचक्काले शब्दसम्पन्नया गिरा उत्तङ्ग उवाच अन्यस्मिन् करणीये तु कार्ये पार्थिवसत्तम बाल्यादिवान्यादेवत्वं कुरुषे कृपसत्तम सौतिरुवाच हे मुक्तस्तु विप्रेण स राजा जनमेजयः अर्थयित्वा यथा न्यायं प्रत्युवाच द्विजोत्तमं जनमेजय उवाच आसां प्रजानां परिपालनेन स्वं क्षत्रधर्मं परिपालयामि प्रब्रूहि मे किं करणीयमध्ये येनासि कार्येण समागतस्त्वं सौतिरुवाच स एव मुक्तस्तु नृपोत्तमेन द्विजोत्तमः पुण्यकृतां वरिष्ठः उवाच राजानमदीनसत्वं स्वमेव कार्यं नृपते कुरुष्व उत्तङ्ग उवाच तक्षकेन महीन्द्रेन्द्र येन ते हिंसितः पिता तस्मै प्रतिकुरुष्वत्वं फन्नकाय दुरात्मने कार्यकालं हि मन्येऽहं विधिदृष्टस्य कर्मणः तद्गच्छापचितिं राजन् पितुस्तस्य महात्मनः येन क्यनपराधीस दष्टो दुष्टान्तरात्मना पञ्चत्वमगमद्राजा वज्राहत इव द्रुमः बलदर्पसमुत्सिक्तस्तक्षकः पन्नगाधमः कार्यं कृतवान् पापो योदशत् पितरं तव आदर्शिवंशगोप्तारम् अमरप्रतिमं नृपं यासुं काश्यपं जैव निवर्तयत पापकृत् होतुम् अर्हति तं पापं ज्वलिदेहव्यवाहने सर्पसत्रे महाराज त्वरितं तद्विधीयताम् एवं विदुश्चापचितिं कृतवां त्वं भविष्यति मम प्रियं च सुमहद् कृतं राजन् भविष्यति कर्मणः पृथिवीपाल मम येन दुरात्मना विग्रहः कृतो महाराज गुर्वर्तं चरतो नखम् सौतिरुवाच एतच्छ्रुत्वा तु नृपतिः तक्षकाय चुकोपः उत्तङ्गवाक्यहविषा दीप्तोऽग्निर्हविषा यथा अपृच्छत् स तदा राजा मन्त्रिणस्तान् सुदुःखितः उत्तङ्गस्यैव सान्निध्ये पितुः स्वर्गगतिं प्रति तदैव हितराजेन्द्रो दुःखशोकाप्लुतोऽभवत् यदैव वृत्तं पितरम् उत्तङ्गाद् अशृणोत् तदा श्रीहरये नमः। इति श्रीमहाभारते आदिपर्वणि पौष्यपर्वणि तृतीयोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं
கோவிந்த கோவிந்த